सर्वेभ्यः कक्ष्यां प्रति स्वागतम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रीगुरुभ्यो नमः। श्रूयमाणः खलु मम ध्वनिः? नमस्कारः आचार्य, सुप्रभातम्। आम्, श्रूयते आचार्य। अस्तु अस्तु। तर्हि एतावत्पर्यन्तं किं चिन्तितम् इति स्मर्यते वा? कानिचन दिनानि जातानि, कक्षा न आसीत्। कियदस्माभिः पठितम् इति किञ्चित् स्मर्यते वा? एकाजनेकाग्रहणं तु लोकतः एव ज्ञास्यते इति इति एकं साधितम्। हम्म। सम्यक् वा? इत्युक्ते यदि वर्णानाम् एकत्वं स्वीक्रियते तर्हि तत्र दोषत्रयं यद् दर्शितम् आसीत् तद् दोषत्रयमपि वारितम्। सम्यक् वा? एतावत् चिन्तनम् अस्माभिः कृतमस्ति। इतः परं किं चिन्तनीयमस्ति इत्युक्ते तत्र अग्रिमं वार्तिकम् आरभ्यते। आन्यभाव्यं तु कालशब्दव्यवायात् इति। एतावत् स्पष्टमस्ति खलु? एतद्विषये किमपि प्रष्टव्यं नास्ति खलु? अहं तु तीव्रतया भ्रमामि महोदये, परन्तु कालान्तरेण आगच्छति इति अवगम्यते इति मन्ये। अग्रे अहं श्रोतुं सज्जा अस्मि। अस्तु अस्तु। तर्हि पश्यन्तु, एतावत् पर्यन्तं किं चिन्तनं कृतम् इत्युक्ते व्यक्तिपक्षे व्यक्तिपक्षे वर्णानाम् एकत्वं प्रतिपादितं तैः, एवं खलु? व्यक्तिपक्षे एतावत्पर्यन्तम् अस्माभिः चिन्तितः। तत्र व्यक्तिपक्षे वर्णानाम् एकत्वं वक्तुं शक्यते इति एतावत्पर्यन्तं प्रतिपादनं कृतं। तत्र वस्तुतः दोषाः अपि दर्शिताः आसन्, पुनश्च ते दोषाः वारिताः। तर्हि एतावता किं जातम् इत्युक्ते व्यक्तिपक्षे वर्णानाम् एकत्वं प्रतिपादितं वर्तते व्यक्तिवादिना। सम्यक् वा? इतः परं जातिपक्षे वर्णानाम् एकत्वं प्रतिपाद्यते। अवगतं वा? इतः परं कः विषयः आरभ्यते इति मया पूर्वपीठिका केवलम् उक्ता। एतावत्पर्यन्तं यत् चिन्तनं कृतं तद् व्यक्तिपक्षमादाय कृतं। व्यक्तिपक्षे किं कृतमस्ति? वर्णानाम् एकत्वं च प्रतिपादितम्। इतः परं जातिपक्षः चिन्त्यते। यतः अस्माभिः व्यक्तिपक्षोऽपि स्वीक्रियते, जातिपक्षोऽपि खलु आश्रियते। तर्हि पक्षद्वयमपि आश्रियते इति कृत्वा किं क्रियते इदानीमत्र? पक्षद्वयमपि प्रतिपाद्यते। तत्र प्रथमः पक्षः एतावता चिन्तितः, क्षम्यतां, पक्षः। इतः परं जातिपक्षः प्रतिपाद्यते। तत्र प्रथमं वार्तिकमस्ति आन्यभाव्यं तु कालशब्दव्यवायात्। किं वदति सः? आन्यभाव्यम् इति शब्दस्य अन्यस्य भावः, अन्यभावः। सम्यक् वा? ततः महोदय स्वार्थे शञ्प्रत्यये कृते स्क्रीन् न वृद्ध्यादिकं स्थापितं भवति। महोदय, क्षम्यतां। स्क्रीन् मध्ये न PDF न श्रूयते? स्थापितम्। क्षम्यताम्। तदपि किन्तु तृतीय आक्षेपनिराकरणभाष्यं न कृतम् इति अहं चिन्तयामि। यद्यपि उच्यते इति ततः आरभ्यते इति। तत् त्यक्तमासीत् वा मया? आम्, तद् न कृतम् इति। अस्तु अस्तु अस्तु। अहमेकवारं PDF शेर् करोमि, तिष्ठन्तु। एकं क्षणं। दृश्यमानं वा?
प्रथमपुटं दृश्यते। हा अस्तु तर्हि तृतीय दोषः न वारितः इति खलु। अस्तु तदेव आदौ पश्यामः। तत्र तृतीयः दोषः कः उक्तः आसीत् इति चेत् एकः एव अकारः इति कृत्वा युगपत् अनेकैः उच्चारणं कर्तुं न शक्येत इति दोषः तत्र प्रदर्शितः आसीत्, एवं खलु। अतः तत्र इतः परं श्रूयते खलु। श्रूयते आं श्रूयते। श्रूयते। अतः इतः परं तत्र कथं तं दोषं वारयन्ति इति चेत् पठन्ति वा केऽपि? यदप्युच्यते इत्यतः यदप्युच्यते द्रव्यवच्चोपचाराः प्राप्नुवन्ति। भवेत् यदसम्भविकार्यं तन्नानेको युगपत् कुर्यात्। यत्तु खलु सम्भवि कार्यमनेकोऽपि तद्युगपत् करोति। तद्यथा घटस्य दर्शनं स्पर्शनं च। सम्भवि चेदं कार्यम् अकारस्य उच्चारणं नाम अनेकोऽपि तद्युगपत् करिष्यति। सम्भवि चेत् पश्यन्तु, इतः परम् अत्र तदेव किम् उच्यमानमस्ति इत्युक्ते कः आक्षेपः कृतः आसीत् तैः? अकारः एकः एव इति कृत्वा एकम् अकारम् एकः एव एकस्मिन् काले उच्चारयितुं शक्नोति, सर्वैः अपि किं न कर्तुं शक्यते, अकारस्य उच्चारणं सकृत् एकस्मिन्नेव काले कर्तुं न शक्यते इति उच्यमानमस्ति अत्र। सम्यक् वा? यथा इदानीं पश्यन्तु, तैः किम् उक्तमासीत्? घटः, घटेन एकस्मिन् काले एकेनैव कार्यं कर्तुं शक्यते। तर्हि तथैव अत्रापि एकः एव अकारः इति कृत्वा तस्य अकारस्य उच्चारणम् एकः एव कुर्यात्। परन्तु तथा तु नास्ति, अनेके जनाः युगपद् अकारम् उच्चारयन्ति। तत् कथं तर्हि इति चेत् तत्र लोके कथं व्यवहारः अस्ति इत्युक्ते यद् कार्यं कर्तुं शक्यते सकृत् अनेकैः तत्तु कार्यं क्रियते एव। यथा इदानीं घटस्य दर्शनरूपक्रिया अस्ति अथवा तु घटस्य स्पर्शनरूपा वा क्रिया अस्ति। सम्यक् वा? तर्हि तत्र तया 10 जनाः वा तं घटं द्रष्टुं शक्नुवन्ति युगपत् एकस्मिन्नेव काले, अथवा तु 10 जनाः वा तस्य घटस्य स्पर्शमपि कर्तुं शक्नुवन्ति एकस्मिन्नेव काले।
एवं खलु तर्हि यद् सम्भवी कार्यमस्ति तत्तु युगपत् क्रियते एव। यद् कार्यं युगपत् कर्तुं न शक्यते तत् कार्यं न क्रियते सत्यं, परन्तु यत्र सम्भवः वर्तते तत्र तु किं क्रियते, युगपत् कार्यं क्रियते एव इति कृत्वा अत्र प्रकृतेऽपि आकारस्य उच्चारणरूपं यत् कार्यं तत् सकृत् एकस्मिन्नेव काले अनेके जनाः कर्तुं शक्नुवन्ति, सम्यक् वा? इति कृत्वा किं क्रियते, तत् कार्यं क्रियते। तस्मात् भवद्भिः यः दोषः उक्तः युगपत् अनेकैः उच्चारयितुं न शक्यते इति, सः दोषः अत्र न भवति इति दोषस्य वारणं कृतम्। सम्यक् वा? एकवारं पङ्क्तिं पठामि, यदि समन्वयः न भवति तर्हि प्रष्टुं शक्यते। यदपि उच्यते द्रव्यवच्च उपचाराः प्राप्नुवन्ति, भवेत् यत् असम्भवि कार्यं तत् न अनेकः युगपत् कुर्यात्। यत्तु खलु सम्भवि कार्यम् अनेकोऽपि तद्युगपत् करोति, तद्यथा घटस्य दर्शनं स्पर्शनं च सम्भवि च इदं कार्यम् अकारस्य उच्चारणं नाम अनेकः अपि तद्युगपत् करिष्यति। सम्यक् वा? अकारस्य उच्चारणरूपं यत् कार्यं तत् सम्भवि वर्तते इति कृत्वा, नाम तत्र युगपद् अनेकैः उच्चारणं कर्तुं शक्यते इति सम्भवः अस्ति इति कृत्वा किं भवति, अनेकैः एकस्मिन्नेव काले उच्चारणं क्रियते, तत्र दोषः नास्ति इति दोषः वारितः। स्पष्टं वा? स्पष्टम्। तत्र प्रदीपेऽपि तदेव उच्यते, किम्, एकस्यैव अकारस्य युगपत् स्थानकरणनिष्पन्नध्वनिव्यङ्ग्यत्वात् सर्वे इत्यर्थः इति उक्तं। तत्र यः अकारः तस्य स्थानं पुनश्च करणं, तत्र करणम् इति शब्देन किं प्रयत्नः गृह्यते। करणम् इति शब्देन प्रयत्नः गृह्यते, बाह्यप्रयत्नः। अस्तु वा? अग्रे किं, स्थानकरणनिष्पन्नध्वनि व्यङ्ग्यः कः वर्तते, अकारः। तादृशस्य अकारस्य सर्वैरपि उच्चारणं कर्तुं शक्यते इति सम्भवः वर्तते इत्यर्थः। स्थानमित्यनेन अकारस्य उच्चारणस्थानं स्वीकर्तव्यं, करणमित्यनेन प्रयत्नः स्वीकर्तव्यः। तर्हि स्थानकरणनिष्पन्नः निष्पन्ना या ध्वनिः तद्ध्वनिव्यङ्ग्यः भवति अकारः। सम्यक् वा? अकुह विसर्जनीयानां कण्ठः, तर्हि कण्ठस्थाने निष्पन्ना या ध्वनिः तद्ध्वनिना किं क्रियते, अकारः अभिव्यज्यते। तर्हि अभिव्यङ्ग्यः यः अकारः तस्य सकृत् अनेकैः किं कर्तुं शक्यते, उच्चारणं कर्तुं शक्यते। तदेव प्रतिपकारः तत्र वदति, एकस्यैव अकारस्य युगपत् स्थानकरणनिष्पन्नध्वनिव्यङ्ग्यत्वात् सर्वैः उच्चारणं कर्तुं शक्यम् इति सम्भवः वर्तते इत्याशयः। स्पष्टम्? स्पष्टम्। तर्हि एतावत्पर्यन्तं व्यक्तिपक्षे वर्णानाम् एकत्वं कथम् इति प्रतिपादितं, तत्र दोषाः अपि दर्शिताः, तेषां दोषाणां वारणमपि कृतम्। इतः परं जातिवादी किञ्चित् वदति। जातिवादी किं वदति इति अग्रिमं वार्तिकम् आरभ्यते। आन्यभाव्यं तु कालशब्दव्यवायात्। किं वदति, अकारः यः वर्तते सः न एकः एव, अपि तु भिन्नः भिन्नः। कथं ज्ञायते तत् इति चेत् तत्र कालशब्दव्यवायात् इति हेतुं दर्शयन्ति। आन्यभाव्यम् इति शब्दस्य कः अर्थः इत्युक्ते अन्यस्य भावः, अन्यभावः। ततः पुनः स्वार्थे शय्यप्रत्यये कृते वृद्ध्यादिकं सर्वं भवति, तदा तस्य भावः इत्यर्थे भावे शय्यप्रत्यये कृते आन्यभाव्यम् इति शब्दः सिद्ध्यति। सम्यक् वा? तर्हि आन्यभाव्यम् इत्युक्ते अन्यस्य भावः, अर्थात् भिन्नम् इत्यर्थः, भिन्नत्वम् उच्यमानम्। तर्हि आकारः भिन्नः कुतः, कालशब्दव्यवायात् इति हेतुः तत्र दृश्यते। मध्ये काल पुनश्च शब्दानां व्यवधानं वर्तते इति कृत्वा आकारः भिन्नः भिन्नः इति ज्ञायते इति वार्तिकस्य अर्थः। अवगतः वा? वार्तिकस्य अर्थः अवगतः वा? आं भगिनि। पठन्ति वा अग्रे?
आन्यभाव्यं तु शब्दव्यवायात् आन्यभावं तु अकारस्य कुतः कालशब्दव्यवायात् कालव्यवायात् शब्दव्यवायात् च कालव्यवायात् दण्ड अग्रं शब्दव्यवायात् दण्डः न च एकस्य आत्मनो व्यवायेन भवितव्यं भवति चेत् भवति भाव्यम् अकारस्य अकारः भिन्नः भिन्नः अतः अकारस्य आन्यभाव्यत्वं वर्तते इति इतः परमत्र प्रतिपाद्यमानमस्ति कथं सः अकारः भिन्नः भिन्नः इति ज्ञायते इति चेत् कालव्यवायात् पुनश्च शब्दव्यवायात् व्यवायः इत्युक्ते व्यवधानम् इत्यर्थः सम्यक् वा तर्हि कालव्यवधानं वर्तते पुनश्च शब्दव्यवधानम् अस्ति इति कृत्वा तद्व्यवधानात् किं ज्ञायते आकाराणां भेदः अस्ति इति ज्ञायते तत्र उदाहरणं दर्शयन्ति कालव्यवायस्य उदाहरणं यथा दण्ड अग्रम् इति उदाहरणमस्ति दण्ड इत्यत्र डकारोत्तरवर्ती यः अकारः वर्तते पुनश्च अग्रम् इत्यत्र यः अकारः वर्तते तयोर्मध्ये किञ्चित् कालः अस्ति पश्यन्तु दण्ड इति उच्चार्य मया अनन्तरं किं क्रियते अग्रम् इति उच्चारणं क्रियते तर्हि डकारोत्तरवर्ती अकारस्य पुनश्च अग्रम् इत्यत्र विद्यमानः यः अकारः वर्तते तयोर्मध्ये कालः व्यवधायकः इति कृत्वा ज्ञायते एतयोः अकारयोः एकत्वं नास्ति अपि तु अकारद्वयमपि भिन्नं भिन्नम् इति ज्ञायते सम्यक् वा एवमेव शब्दव्यवायस्य उदाहरणं वक्तव्यं चेत् यथा दण्डः इति अस्ति अत्र शब्द इत्यनेन वर्णः स्वीकर्तव्यः दकारोत्तरवर्ती यः अकारः वर्तते पुनश्च डकारोत्तरवर्ती यः अकारः वर्तते तयोर्मध्ये णकारः व्यवधायकः अस्ति सम्यक् वा तर्हि अत्र वर्णव्यवधानम् अस्ति इति कृत्वा किं ज्ञायते यः अकारः सः एकः न अपि तु भिन्नः भिन्नः इति ज्ञायते अवगतं वा आम् यदि अवगतम् यदि पश्यन्तु एकः एव आकारः स्यात् तर्हि तत्र व्यवधानं न भवेत् व्यवधानं तत्र न भवितव्यं परन्तु किं व्यवधानम् अस्ति इति कृत्वा ज्ञायते आकारः यः अस्ति सः एकः एव न अपि तु यः आकारः सः भिन्नः भिन्नः इति ज्ञायते स्पष्टं आचार्ये खलु आचार्ये हा अत्र एका शङ्का अस्ति हा अत्र दण्ड अग्रः तर्हि अत्र सर्वे सर्वाणि व्यञ्जनानि तु स्वराश्रितानि खलु तर्हि एतादृशभेदः तु सर्वत्र भवेत् एव यतोहि व्यञ्जनानाम् उच्चारणं तु स्वरेण विना नैव शक्यं तर्हि हा एतादृशभेदः तु सर्वत्र भवति एव अत्र तर्हि भेदः कथं अस्ति पश्यन्तु अत्र भेदः इति न उच्यमानम् अत्र किं तैः उदाहरणे दर्श्यमानमस्ति इत्युक्ते अहं दण्ड इति उच्चारयामि तदनन्तरं किञ्चित् कालं त्यक्त्वा मया दण्ड अग्रम् इति उच्चारणं क्रियते सम्यक् वा तर्हि आमां तत्र दण्ड इत्यत्र यः आकारः वर्तते पुनश्च अग्रम् इत्यत्र यः आकारः वर्तते तयोर्मध्ये किञ्चित् कालः वर्तते इति आम् तत्र तु एकमात्रिकालः तु भवति एव न आचार्य अकारस्य एकमात्रिकालः अस्ति चेत् इति न उच्यमानमस्ति अत्र कालः इत्यनेन अकारस्य यः कालः सः न विवक्षितः तर्हि अपि तु पदद्वयोः उच्चारणमध्ये किञ्चित् कालः भवति पश्यन्तु तद्विवक्षितम् अस्तु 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 हा तत्रापि एकमात्रकालः इति स एव कालः परन्तु अकार उच्चारणस्य यः कालः सः इति न दण्ड इति पदम् उच्चार्यते चेत् पश्चात् मया यदा अग्रम् इति उच्चार्यते तदा तयोर्मध्ये किञ्चित् कालः मया स्वीक्रियते पश्चात् अहम् अग्रम् इति उच्चारयामि आम् तर्हि तत्र सः कालः तत्र व्यवधायकः अस्तु अकारयोर्मध्ये सम्यक् वा अतः तयोः अकारयोः एकत्वं न अपि तु भिन्नः भिन्नः सः आकारः इति ज्ञायते इति तत्र पूर्वपक्षिणः आशयः अयम् सम्यक् वा आम् अवगतम् हा अवगतं खलु आम् तावत् शब्दव्यवहारात् अपि इति वदामः अत्र किं शब्दानां व्यवधानम् अस्ति दण्डः मध्ये हा केवलं एवं दण्डः इत्यत्र णकारः वर्णः व्यवधायकः अस्ति एकवारं पङ्क्तिं पठामि अहं पुनः आम् समन्वयः भवति वा इति आन्यभाव्यं तु कालशब्दव्यवायात् आन्यभाव्यं तु अकारस्य कुतः कालशब्दव्यवायात्
कालव्यवायात् शब्दव्यवायात् च कालव्यवायात् उदाहरणं दर्शयन्ति दण्ड अग्रम शब्दव्यवायात् दण्डः न च एकस्यात्मनः व्यवायेन भवितव्यं भवति चेत् भवत्यान्यभाव्यम् अकारस्य एकस्यात्मनः अर्थात् एकत्वं यस्य वर्तते तत्र किं न भवितव्यं व्यवधानेन न भवितव्यम् यदि तु व्यवधानं भवति तर्हि तत्र एकत्वं नास्ति अपि तु आन्यभाव्यमेव इत्यर्थः स्पष्टम् स्पष्टम् अर्थात् आचार्ये एकत्वं यत्र अस्ति तत्र व्यवधानं न स्वीकर्तव्यम्। न व्यवधानं भवति एव इति कृत्वा अत्र एकत्वं वक्तुं न शक्यते इति आशयः व्यवधानं भवति इति मत्वा एव अस्तु। व्यवधानं सर्वत्रापि अस्ति इति कृत्वा सः आकारः न एकः अपि तु भिन्नः भिन्नः इति ज्ञायते इत्याशयः अस्तु। एकत्वं न इत्यर्थः हा प्रदीपं पठन्ति वा एवं परिहृतेष्वपि तत्र दोषेषु न्यायेन अकारस्य भेदं साधयति आन्यभाव्यमिति अन्यस्य भावः अन्यभावः ततो ब्राह्मणादिषु स्वार्थे विधानार्थं पाठात् स्वार्थे स्यन् अथवा अन्यो भावः अन्यद्वस्तु तस्य भावः इति भावे स्यन् इह कालशब्दाभ्यां व्यवधानं भिन्नानां दृष्टम् यथा असंहितायाम् अ इ उ इत्यादीनां कालव्यवायः धृतिरित्यादौ शब्दस्य व्यवायः तत्र तकारेण ऋकार एकारयोः व्यवधानात् एकत्वे तु व्यवायः न दृष्टः यथा अ इति केवल उकारः उच्चार्यते केवलोकारः उच्चार्यते तस्माद् उदात्तादिगुणभेदात् कालशब्दव्यवायात् च नानात्वम् अकारस्य प्रत्यभिज्ञानं तु अत्वादिसामान्यनिबन्धनम् यद्यपि शब्दव्यवायेऽपि कालव्यवायः अस्ति तथापि कालव्यवायः एव द्विधा दर्शितः शब्दशून्यः शब्दवांश्च इदानीं प्रतिपकारः अत्र तमेव विषयं प्रतिपादयति तत्र एकः आक्षेपः तेन आदौ सः किं वदति इत्युक्ते एतावत्पर्यन्तं व्यक्तिपक्षे यद्यपि वर्णानाम् एकत्वम् आदाय तत्र एकत्वस्वीकारे दोषान् दर्शयित्वा तस्य परिहारः अपि उक्तः परिहारम् उक्त्वा इतः परं किं करोति इत्युक्ते आन्यभाव्यत्वम् अर्थात् तु नानात्वम् अकारस्य प्रतिपादयति इति प्रतिज्ञां करोति सः तत्र आन्यभाव्यं नाम किम् इति चेत् तस्य शब्दस्य अर्थं वदति अन्यस्य भावः अन्यभावः अतः ब्राह्मणादिषु स्वार्थे शून्यप्रत्ययः विहितः वर्तते सः अत्रापि शून्यप्रत्ययः स्वार्थे विधीयते ततः किं सिद्ध्यति तेन आन्यभाव्यम् अन्यत्वम् इत्यर्थः प्राप्यते भावे शून्यप्रत्यये कृते अन्यभावशब्दस्य अन्यत्वम् इत्यर्थः प्रतिपाद्यते अत्र सम्यक् वा किम् अन्यभाव इति शब्दस्य अन्यत्वमर्थः तस्मात् भावे शनी कृते अन्यत्वत्वम् इत्यर्थः लब्धो भवति इदानीं पश्यन्तु स्वतः एव किमस्ति तस्य अन्यत्वम् इत्यर्थः वर्तते तत्र पुनः भावे प्रत्ययः क्रियते इति कृत्वा अन्यत्वत्वम् इत्यर्थः इदानीं प्राप्यते सः अर्थः तु अत्र वस्तुतः न विवक्षितः वर्तते अतः किं क्रियते स्वार्थे एव प्रत्ययः स्वीक्रियते भावे प्रत्ययः न स्वीक्रियते अवगतं वा आम् अवगतम् यदि स्वार्थे प्रत्ययः क्रियते तर्हि अन्यभाव इति यः अर्थः तदर्थे पुनः प्रत्ययः कृतः इति कृत्वा अन्यत्वत्वम् इत्यर्थः लब्धः भवति परन्तु सः अर्थः अत्र न विवक्षितः अस्ति इति कृत्वा स्वार्थे शून्यप्रत्ययः स्वीक्रियते अस्तु वा तेन तु अन्यत्वम् इत्येव अर्थः लब्धः भवति अतः अत्र तैः पश्यन्तु किं द्वयं दर्शितमस्ति प्रथमं किं वदति
एवं परिहृतेषु अपि तत्र दोषेषु न्यायेन अकारस्य भेदं साधयति आन्यभाव्यमिति। अन्यस्य भावः अन्यभावः ततः ब्राह्मणादिषु स्वार्थे विधानार्थं पाठात् स्वार्थे शनिप्रत्ययः भावे न अपि तु स्वार्थे इतोपि एकं भावे अपि तत्र दर्शयति अथवा अन्यः भावः अन्यद्वस्तु तस्य भावः इति भावे शनि भावेऽपि शनि भवितुमर्हति किं स्वार्थेऽपि शनि भवितुमर्हति इत्यर्थः। परन्तु यदा भावे शनि प्रत्ययः क्रियते तदा तु किं भवति अन्यद् वस्तु इत्यर्थः प्राप्यते अर्थात् अन्यत्वम् इत्यर्थः प्राप्यते। सम्यक् वा अवगतं वा? तर्हि भावे वा करणे शै इत्यनेन अत्र अर्थभेदः कृतः अस्ति। एवमेव सत्यम् अर्थभेदः वर्तते। आमां ज्ञातम्। अग्रे इदानीं पुनः कालशब्दाभ्यां व्यवधानं यत्र इत्युक्ते काले कालव्यवधानं पुनश्च शब्दव्यवधानं तत्रैव दृष्टं यत्र भेदः विवक्षितः। यथा तत्र असंहितायाम् अ इ उ पश्यन्तु यदा अस्माभिः अ इ उ इति माहेश्वरसूत्राणि पठ्यन्ते माहेश्वरसूत्राणि यत्र पठितानि सन्ति तत्र अ इ उ इति तत्र कालव्यवधानं वर्तते। अकारः अन्यः इकारः अन्यः उकारः अन्यः इति कृत्वा तत्र किं कृतमस्ति कालव्यवधानम् उक्तमस्ति। तर्हि कालव्यवधानं पुनश्च शब्दव्यवधानं कुत्र इति चेत् यत्र भेदः विवक्षितः तत्र। सम्यक् वा? यथा अ इ उ इत्यादिषु किं दृश्यते व्यवायः दृश्यते तत्र तेषां भेदः विवक्षितः इति कृत्वा तेषां मध्ये किमस्ति कालः व्यवधायकः अस्ति। तेन किं ज्ञायते अकार इकार उकाराणां भेदः वर्तते इति ज्ञायते। एवमेव आचार्य अत्र काल इत्यनेन किं स्वीकृतमस्ति? काल इत्यनेन तदेव मात्रादिकं मात्रादिकं तर्हि सर्वस्य एक एवमेव एव मात्रा खलु? किं किम् अ इ उ इत्यत्र सर्वस्य एका एव मात्रा अस्ति। तथा न पश्यन्तु अकारम् उच्चार्य हा पश्चात् मया किञ्चित् अर्धमात्राकालं वा त्यक्त्वा अनन्तरं विकारः उच्चार्यते। आमामां तावत् सम्यक् वा? अस्तु। तर्हि वर्णानाम् वर्णयोः उच्चारणमध्ये यः कालः खलु सः उच्यमानः अस्ति अत्र। आम् आचार्य अवगतम्। एवमेव व्यवधानं कुत्र दृष्टम् इत्युक्ते यत्र भेदः विवक्षितः तत्र यथा धृतिः इति एकं पदमस्ति। धृतिः इत्यत्र ऋकार धृ इत्यत्र विद्यमानः ऋकारः पुनश्च तकारोत्तरवर्ती यः इकारः वर्तते ऋकार इकारयोः भेदः अस्ति इति दर्शयितुं तत्र तकारः व्यवधायकः अस्ति। ऋकारः भिन्नः इकारः भिन्नः इति तत्र तकारः व्यवधायकः अस्ति इति कृत्वा तत्र किं ज्ञायते भेदः ज्ञायते। तर्हि यत्र भेदः विवक्षितः तत्र कालशब्दानां व्यवधानं स्वीक्रियमाणमस्ति। तर्हि प्रकृते अपि दण्ड अग्रम इत्यादिषु किमस्ति कालशब्दानां व्यवधानमस्ति इति कृत्वा ज्ञायते अकारः एकः न अपि तु भिन्नः भिन्नः इति। स्पष्टम्? स्पष्टम्। यदि वर्णानाम् एकत्वं विवक्षितं स्यात् तर्हि तत्र किं नास्ति भेदः न दृश्यते। यथा अ इति उच्चारयामि केवलम् अ तत्र किं नास्ति किमपि व्यवधानं नास्ति तत्र स एकः एव इति कृत्वा। सम्यक् वा? तदेव तत्र उच्यते। तर्हि इदानीं अकारः एकः एव वा अकारः भिन्नः भिन्नः न वा तत्र इति चेत् अकारस्य नानात्वं कथम् उच्यते इति चेत् उदात्तादिगुणभेदेन तत्र किं क्रियते अकारादिगुणभेदेन अथवा तु कालव्यवधानम् आदाय वा अथवा तु शब्दव्यवधानम् आदाय वा अकारस्य नानात्वं प्रतिपाद्यते। यदि एकत्वमिष्टं तर्हि तत्र अन्येषां व्यवधानं न वक्तव्यं। यदि तु अन्ये व्यवधायकाः तर्हि सः अकारः न एकः अपि तु नाना इति ज्ञायते। तर्हि इदानीं किं यदि अकारः एकः एव तर्हि तत्र प्रत्यभिज्ञा कथं भवति? प्रत्यभिज्ञा नाम किमिति ज्ञायते वा?
अवगमनम् इति वा? प्रत्यभिज्ञानम् इत्युक्ते यथा न्यायेषु सोऽयं देवदत्तः इति उच्यते। हा, पूर्वं यद् मया दृष्टं तदेव इदानीं यदि मया अत्र पुनः दृश्यमानं पुनः यदा अहं पश्यामि खलु तदा मया स्मर्यते किमिति, ओ तत्र मया कश्चन दृष्टः आसीत् सः एव अयम् इति ज्ञानं भवति खलु मह्यं। तस्य कृते प्रत्यभिज्ञा इति उच्यते। पूर्वं दृष्टम् अधुना वर्तमानकाले यदि अहं पश्यामि तर्हि तस्मिन् काले अहं यत् स्मरामि खलु तस्य कृते प्रत्यभिज्ञा इति उच्यते। अवगतं वा? आमां स्पष्टम्। तर्हि इ अकारः एकः एव यदि तर्हि तत्र प्रत्यभिज्ञा कथं भवति? सः अयम् इति तु वक्तुं न शक्यते इदानीं। सम्यक् वा? एवं खलु? उदात्तः अकारः किम् अन्यः आचार्य एकवारं पुनश्च वदति किम् इदानीं किम् उक्तवती? प्रत्यभिज्ञा इति प्रत्यभिज्ञानम् इदानीम् अस्मिन् पक्षे कथं स्यात् इति वदन्ति। प्रत्यभिज्ञानं नाम किम् इत्युक्ते पूर्वं मया किञ्चित् दृष्टम्, अस्तु वा? पूर्वं किञ्चित् दृष्टं तदनन्तरम् अहं क्वचित् पुनः यदि पश्यामि, इदानीं मया किमस्ति, एका काचित् रमा इति नामिका एका बालिका अस्ति। हा, सा मया क्वचित् दृष्टा आसीत् स्थाने, क्वचित् स्थाने। अहम् इदानीं क्वचित् गता अस्मि, तत्र सा मह्यं पुनः प्राप्ता। सम्यक् वा? तर्हि अहं किं स्मरामि? सा रमा तद्ये मया या दृष्टा आसीत् सा एव रमा इयम् इति मम कृते ज्ञानं भवति। सत्यम्? आम् आचार्य, तत् ज्ञातम्। अग्रे किम् उक्तवती? पूर्वं मया अग्रे या दृष्टा आसीत् सा इयम् इति ज्ञानं मह्यं तत्र यथा भवति तथा इदानीं यदि अत्र अकारस्य नानात्वम् एकः एव अकारः न अपि तु भिन्नः भिन्नः इति यदि उच्यते तर्हि तथा प्रत्यभिज्ञानमत्र वक्तुं शक्यते वा? सा एव रमा इयम् इति कृत्वा मह्यं प्रत्यभिज्ञानं तत्र जायमानम्। परन्तु अकारः पूर्वं यः मया दृष्टः सः अन्यः, इदानीं यः अकारः दृश्यते सः अपि अन्यः, तर्हि सः एव अयं सोऽयम् अकारः इति प्रत्यभिज्ञानं भवितुमर्हति वा? आमाम् अवगतम् आचार्य। न अर्हति खलु? इत्युक्ते बुद्धौ यत् पूर्वं यत् संस्कारः अस्ति अकारस्य हा इदानीमपि तथैव संस्कारः भवति एव। हा, आमाम् इत्युक्ते पूर्वं मया दृष्टः यः अकारः सः अन्यः। हा, इदानीम् अहं यम् अकारं पश्यामि सोऽपि अकारः अन्यः, यतः अकारस्य नानात्वम् इति अस्माभिः स्वीकृतमस्ति। सत्यं खलु? तर्हि सः एव अयम् अकारः इति मया वक्तुं न शक्यते। यथा तत्र सा इयं रमा इति उच्यते, यतः रमा एका एव, तथा अत्र अकारः तु एकः न इति कृत्वा सोऽयम् अकारः इति मया वक्तुं न शक्यते खलु? तर्हि कथमिदानीम् अत्र प्रत्यभिज्ञानं स्यात् इति चेत् प्रत्यभिज्ञानं तु अत्वजातिमादाय तत्र प्रत्यभिज्ञानं स्वीक्रियते। यद्यपि सः पूर्वं दृष्टः अकारः भिन्नः, इदानीं यम् अकारम् अहं पश्यन्ती अस्मि सः अपि अकारः भिन्नः, तथापि अत्वं तु उभयत्र अस्ति एव समानम्। सत्यं खलु? आम्। अवगम्यमानं वा? अवगम्यते। आम् आचार्य। खलु? तर्हि आम् जातिमादाय किं क्रियते? तत्र प्रत्यभिज्ञानं भवति। सम्यक् वा? यद्यपि शब्दव्यवाये पुनश्च इदानीं पश्यन्तु, अहम् एकं प्रश्नं पृच्छामि। शब्दव्यवायः यत्र अस्ति तत्र शब्दव्यवाये एव कालव्यवायः अपि वक्तुं शक्यते खलु? न हा, पश्यतु पश्यन्तु, तत्र शब्दव्यवायस्य अस्माभिः किम् उदाहरणं दत्तमस्ति? दण्ड दण्डः अग्रम् इति दण्डः उदाहरणं दत्तम्। दण्डः सम्यक् वा? तत्र कालव्यवायः अपि वक्तुं न शक्यते वा? न शक्यते आचार्य। किमर्थं न शक्यते? पश्यन्तु, तत्र दकार दकारोत्तरवर्ती यः अकारः वर्तते तदुच्चारण अनन्तरं किञ्चित् तत्र णकारस्य उच्चारणपर्यन्तं यावान् भागः अपेक्षितः तावद् कालं त्यक्त्वा अनन्तरं खलु अहं डकारोत्तरवर्ती अकारम् उच्चारयामि। परन्तु तेन तु आचार्य तस्य शाब्दबोधः एव न भवति, यतोहि द अनन्तरम् अहम् अनन्तरं न बहुकालेन यदि न न न, तथा न उच्चारणीयं, तथा न उच्चारणीयं। दण्डः इत्येव उच्चारणं क्रियते मया, परन्तु तत्र दकारोत्तरवर्ती अकारः पुनश्च डकारोत्तरवर्ती यः अकारः तयोर्मध्ये लकारः अर्धमात्राकालः तत्र अस्ति व्यवधायकः।
अस्तु आम् सत्यं खलु? तर्हि शब्दव्यवाये एव कालव्यवायः अपि वस्तुतः अन्तर्भवति। सत्यं खलु? तथापि किमर्थं पुनः कालव्यवायः शब्दव्यवायः इति द्वयं पृथक् पृथक् उक्तम् इति चेत् तत्र कालव्यवायः यः सः एव द्विधा, कालव्यवायः एव द्विधा उच्यमानः अस्ति। कथम् इत्युक्ते शब्दशून्यः कालव्यवायः, इतोपि एकः शब्दवान् कालव्यवायः इति द्विधा कालव्यवायः एव अत्र इदानीं दर्श्यमानः वर्तते। न्यायमानं खलु? किमस्ति? आमाचार्य शब्दशून्यव्यवायः। शून्यः कालव्यवायः, शब्दवान् कालव्यवायः इति। यथा इदानीं शब्दशून्यः इत्युक्ते यथा दण्ड अग्रम् इति अस्ति। तत्र डकारोत्तरवर्ती यः आकारः पुनश्च अग्रमिति यः आकारः वर्तते, तयोर्मध्ये किं नास्ति? शब्दः कोऽपि व्यवधायकः नास्ति, तर्हि शब्दशून्यः अयम्। आम् आम् अवगतम्। एवमेव दण्डः इत्यत्र किमस्ति? शब्दः व्यवधायकः अस्ति, तर्हि सः शब्दवान् कालव्यवायः। एवम्। सम्यक् वा? अतः एवं तत्र किमुच्यते? कालव्यवायः एव द्विधा निरूप्यमाणः वर्तते इत्याशयः। एवञ्च जातिवादिना किं कृतम्? अकारस्य नानात्वं प्रतिपादितं जायते। सम्यक् वा? प्रतिपस्य पङ्क्तिः पठनीया वा मया एकवारं? पश्यन्तु, पठामि, यदि समन्वयः न भवति प्रष्टुं शक्यते। एवं परिहृतेष्वपि तत्र दोषेषु न्यायेन अकारस्य भेदं साधयति आन्यभाव्यमिति। अन्यस्य भावः अन्यभावः। ततः ब्राह्मणादिषु स्वार्थे विधानार्थं पाठात् स्वार्थे शञ् अथवा अन्यो भावः अन्यद्वस्तु तस्य भावे इति भावे शञ्। इह कालशब्दाभ्यां व्यवधानं भिन्नानां दृष्टम्। यथा असंहितायाम् अ इ उ इत्यादीनां कालव्यवायः, धृतिरित्यादौ शब्दव्यवायः। तत्र तकारेण ऋकारे ऋकार इकारयोर्व्यवधानात् एकत्वे तु व्यवायः न दृष्टः। यथा अ इति केवलः अकारः उच्चार्यते, तस्माद् उदात्तादिगुणभेदात् कालशब्दव्यवायात् च नानात्वमकारस्य। प्रत्यभिज्ञानं तु अत्वादि सामान्य निबन्धनं, सामान्यमित्युक्ते जाति निबन्धनम् इत्यर्थः। यद्यपि शब्दव्यवायेऽपि कालव्यवायः अस्ति, तथापि कालव्यवायः एव द्विधा दर्शितः, शब्दशून्यः शब्दवान् च इति। स्पष्टम्? आम् स्पष्टम्। एतावत् आम् सर्वेभ्यः अपि स्पष्टमस्ति आम् स्पष्टम् इति स्पष्टमस्ति भावयामि। एतावत् भवतु, अत्र अद्य समापयामः, अग्रिमं श्वः अनुवर्तयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादाः। धन्यवादः आचार्य, धन्यवादाः नमस्कारः सर्वेभ्यः। आचार्य।